Namaskaram. My name is Varun Shankar and I will be chanting Vedic mantras today. I'd like to thank AVG Foundation for teaching me and Ramyanti and Yara for giving me this opportunity. Om Shri Guru Namaha Hari Om Ganana Antwa Ganapati Gum Havamahe Kavim Kavina Mugmasha Vastamam ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान सुवन मुदिविश्चिदसादनम् ॐ श्रीमहागणपतये नमः प्रणो देवी सरस्वती वाजेभिर्वाजिनीयवती दीनां वित्तवद् वाग्देव्यै नमः In today's chant, I'll be reciting mantras to help you have a good day. First, I will be saying Bhagya Suktam, which invokes the energy of Bhaga, who brings good luck. Om Pratarapyam Pratarindragum Havamahe Pratar Mitra Varuna Pratar Ashvina Pratar Bhagam Pushanam Brahmanaspatim Pratar Somamuta Rudragum Havema प्रातः चितं भगम उग्रगम भुवेम वयम पुत्रमिति तेजो विदत्ता आद्रश्चित्यं मन्यमानस्तुरश्चित्राजा चित्यं भगम वक्षीत्याह भग प्रणेतर भग सत्यरातो भगेमां तियमुद वदधन्नः भग प्रणो जनयो विरश्वै भग प्रणुर्वन्तस्याम उदेदानीं भगवन्तस्यामोत प्रकृत उदमत्ये अन्नाम् उदोदिताम् अगवन्त सूर्यस्य वयं देवानागम् सुमतौ स्याम भग एव भगवागुमस्तु देवास्तेन वयं भगवन्तस्याम तन्त्वा भग सर्व इच्छो हवीमि सन्नो भगपुरयेता भुवेह समद्वरायोषसो नमन्तदधिक्रावेव सचिये पदाय अर्वाचीनं वसुविदं भगन्नो रथमिवाश्वा वाचिन आवहन्तु अश्वावतीर्कोमतीर्नौशासो वीरवती सदवच्छन्तु भद्राः कृतं दुहाना विश्वतः प्रपीना यूयं पाद स्वस्तिभिः सदा नः यो माग्ने पाकिनगुम् संतमदा पागम चिकीर्षति अभागम अग्ने तम कुरुमाम अग्ने भागिनम कुरु Next, I will be chanting Medha Suktam. Medha Devi is the goddess of intellect and she will help you make wise decisions throughout the day. Om Medha Devi Vishamana Nagad विश्वाची भद्रा सुमनस्यमाना त्वया दुष्टा नुदमाना दुरुक्तान तहत्वदेम विदते सुवीराः त्वया दुष्ट ऋषिर्भवति देवी त्वया ब्रह्मा गतश्री ऋतत्वया त्वया दुष्टश्चित्रं विन्दते वसुसानो जुषस्त्वत्तविनो नमेते मेधाम् इन्द्रो ततातु मेधान् देवी सरस्वती मेधाम् मे अश्विना वावादत्ताम् पुष्करसजा अप्सरासु च या मेधा गन्धर्वेषु च जन्मनः दैवीं मेधा सरस्वती सामां मेधा सुरविर्जुषकामः स्वाहा आमां मेधा सर्वविश्वरूपा हिरण्यवर्णा जगति जगम्या ऊर्जस्वती पयसा पिन्वमाना सा मां मेधा सुप्रतीकाजुसन्तां मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्र इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो ब्राजो ददातु हंसा हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् Next, I will be invoking Surya with the Gayatri Upasana Mantra. Surya watches over us all day without blinking his eyes. This gives us the energy to go on with our day.
यस्य च सुनीतः शवो देवस्य सानसिं सत्यं चित्तस्सवस्तमं मित्रो जनान् यातेति प्रजानन् मित्रो दातार पृथिवीमुतत्यां मित्र कृष्टीरनिमिषाभिजिष्टे सत्याय हव्यं कृतवद्विदेम प्रसमित्तमत्तो अस्तु प्रयस्वान् हस्त आदित्य शिक्षते व्रतेन न हन्यते न जीयते त्वोतो नैनमगम्भो अस्नो यन्ति तो न दूरात्। Next, I will be chanting Varuna Sukta. Varuna gives us the physical and mental strength to help handle whatever problems come our way during the day. Om Udutamam Varuna Pashamas Madhavadamam Vimadhyam Agushrataya Ata Vayamaditya Vratetava Nagaso Aditayesyama अस्तब्नात्या मृषभो अन्तरिक्षममिमीत वरिमानं पृथिव्या आसीदद्विश्वा भुवनानि सम्राद् विश्वेत्तानि वरुणस्य प्रदानि यत्किञ्चेदं वरुणदेवे जने विद्रोहं मनुष्याश्चरामसि अच्चित्तीयत्वधर्मायोऽपि ममानस्तस्मादेन सो देवरीरिषः कितवासो यद्रिपुर्णदीवीयत्वागा सत्यमुदयन्न विद्म सर्वाता विश्वसुधिरेव देवाता ते श्याम वरुण प्रियासः अवतेहेडो वरुण नमो गिरव यज्ञे विरीमहे हविर्भिः शयन्नस्मव्य वसुर प्रचेतो राजन्ने नागुंसि शिश्रितकृतानि तद्वायामि ब्रह्मणा वन्दमान् तदाशास्ते यजमानो हविर्भिः अहेदमानो वरुणे हवो दिशगुं समान आयुः प्रमोषीः धूमकाय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात्। Indra and Varuna often come together to give the qualities of strength and leadership. This mantra comes in the Udga Shanti. Om Yama Mindra Varuna Yatavya Tanustaye Mamgam Hasomuchatam Yama Mindra Varuna Sahasya Tanustaye Mamgam Hasomuchatam यावा विन्द्रावरुण रक्षस्या तनुस्तये मम गुंहसो मुञ्चतम् यावा विन्द्रावरुण तेजस्या तनुस्तये मम गुंहसो मुञ्चतम् यो वा विन्द्रावरुण वग्नौ शामस्तं वा मेतेनावयजे यो वा विन्द्रावरुण द्विपाच्छु पशशु श्रामस्तं वा मेतेनावयजे यो वा मिन्द्रावरुण चतुष्पाच्छु श्रामस्तं वा मेतेनावयजे यो वा मिन्द्रावरुण गोष्ठे श्रामस्तं वा मेतेनावयजे यो वा मिन्द्रावरुण गृहेषु श्रामस्तं वा मेतेनावयजे यो वा मिन्द्रावरुणाब्सु श्रामस्तं वा मेतेनावयजे यो वा मिन्द्रावरुण औषधीषु श्रामस्तं वा मेतेनावयजे यो वा मिन्द्रावरुण वनस्पतिषु श्रामस्तं वा मेतेनावयजे। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ सर्वं श्रीकृष्णार्पणमस्तु। हरिः ॐ तत्सत्।